त्रिंशत् सर्गः सीता समाश्वासन निर्धारणम्। हनुमानपि विश्रान्त सर्वं शुश्राव तत्त्वतः। सीताया सृजटायाश्च राक्षसीनां च तर्जनम् अवेक्षमाणस्तां देवीं देवतामिव नन्दने। ततो बहुविधां चिन्तां चिन्तयामास वानरः। यां कपीनां सहस्राणि सुबहून्ययुतानि च दिक्षु सर्वासु मार्गन्ते तेयमासादिता मया। चारेण तु सुयुक्तेन शत्रो शक्तिमवेक्षता गूढेन चरता तावत् अवेक्षितमिदं मया। राक्षसानां विशेषश्च पुरी चेयमवेक्षिता राक्षसाधिपतेरस्य प्रभावो रावणस्य च युक्तं तस्य प्रमेयस्य सर्वसत्त्वदयावतः समाश्वासयितुं भार्यां पतिदर्शनकाङ्क्षिणीम् अहमाश्वासयाम्येनां पूर्णचन्द्रनिभाननाम् अदृष्टदुःखां दुःखार्तां दुःखस्यान्तमगच्छतीम्। यदि ह्यहमिमां देवीं शोकोपहतचेतनाम् अनाश्वास्य गमिष्यामि दोषवद्गमनं भवेत्। गते हि मयि तत्रेयं राजपुत्री यशस्विनी परित्राणमविन्दन्ति जानकी जीवितं त्यजेत्। मया च स महाबाहुः पूर्णचन्द्रनिभाननः समाश्वासयितुं न्याय्यः सीतादर्शनलालसः। निशाचरीणां प्रत्यक्षम् अनर्हं चापि भाषणम् कथं नु खलु कर्तव्यम् इदं कृच्छ्रगतो ह्यहम् अनेन रात्रिशेषेण यदि नाश्वास्यते मया सर्वथा नास्ति सन्देहः परित्यक्ष्यति जीवितं। रामश्च यदि पृच्छेन्मां किं मां सीता ब्रवीद्वचः किमहं तं प्रतिब्रूयाम् असम्भाष्य सुमध्यमां। सीता सन्देशरहितं मामितस्त्वरयागतं निर्दहेदपि काकुत्स्थः क्रुद्धस्तीव्रेण चक्षुषा। यदि चोद्योजयिष्यामि भर्तारं रामकारणात् व्यर्थमागमनं तस्य ससैन्यस्य भविष्यति। अन्तरं त्वहमासाद्य राक्षसीनामिह स्थितः शनैराश्वासयिष्यामि सन्ताप बहुलामिमाम्। अहं त्वतितनुश्चैव वानरस्य विशेषतः वाचं चोदाहरिष्यामि मानुषीमिह संस्कृतां। यदि वाचं प्रदास्यामि द्विजातिरेव संस्कृतां रावणं मन्यमाना मां सीता भीता भविष्यति। वानरस्य विशेषेण कथं स्यादभिभाषणम् अवश्यमेव वक्तव्यं मानुषं वाक्यमर्थवत्। मया सान्त्वयितुं शक्या नान्यथेयमनिन्दिता स्थेयमालोक्य मे रूपं जानकी भाषितं तथा। रक्षोभिस्त्रासिता पूर्वं भूयस्त्रासं गमिष्यति ततो जातः परित्रासा शब्दं कुर्यान्मनस्विनी। जानाना मां विशालाक्षी रावणं कामरूपिणं सीतया च कृते शब्दे सहसा राक्षसीगणः नानाप्रहरणो घोरः समेयादन्तकोपमः। ततो मां सम्परिक्षिप्य सर्वतो विकृताननाः वदे च ग्रहणे चैव कुर्युर्यत्नं यथा बलं। तं मां शाखा प्रशाखाश्च स्कन्धांश्चोत्तमशाखिनां दृष्ट्वा विपरिधावन्तं भवेयुर्भयशङ्किताः। मम रूपं च सम्प्रेक्ष्य वने विचरतो महत् राक्षस्यो भयवित्रस्ता भवेयुर्विकृताननाः। ततः कुर्युः समाह्वानं राक्षस्यो रक्षसामपि राक्षसेन्द्रनियुक्तानां राक्षसेन्द्रनिवेशने। ते शूलशक्तिनिस्त्रिंश विविधायुधपाणयः आपतेयुर्विमर्ध्येऽस्मिन् वेगेनोद्वेगकारणात्। समृद्धस्तैस्तु परितो विधमन् रक्षसां फलं शक्नुयां न तु सम्प्राप्तुं परं पारं महोदधेः। मां वा
गृहणीयुराप्लुत्य बहवः शीघ्रकारिणः स्यादियं चागृही सार्था मम च ग्रहणं भवेत् हिंसाभिरुचयो हिंस्युरिमां वा जनकात्मजां विपन्नं स्यात् ततः कार्यं रामसुग्रीवयोरिदम् उद्देशे नष्टमार्गेऽस्मिन् राक्षसैः परिवारिते सागरेण परिक्षिप्ते गुप्ते वसति जानकी विशस्ते वा गृहीते वा रक्षोभिर्मयि संयुगे नान्यं पश्यामि रामस्य साहाय्यं कार्यसाधने सुनृशं च न पश्यामि यो हते मयि वानरः शतयोजनविस्तीर्णं लङ्घयेत महोदधिं कामं हन्तुं समर्थोऽस्मि सहस्राण्यपि रक्षसां न तु शक्ष्यामि सम्प्राप्तुं परं महोदधेः असत्यानि च युद्धानि संशयो मे न रोचते कश्च निस्संशयं कार्यं कुर्यात् प्राज्ञ संशयं प्राणत्यागश्च वैदेह्या भवेदनभिभाषणे एष दोषो महान् हि स्यान्मम सीताभिभाषणे भूताश्चार्ता विनश्यन्ति देशकालविरोधिताः विक्लवं दूतमासाद्य तमः सूर्योदये यथा अर्थानर्थान्तरे बुद्धिर्निश्चितापि न शोभते घातयन्ति हि कार्याणि दूतापण्डितमानिनः न विनश्येत् कथं कार्यं वैक्लव्यं न कथं भवेत् लङ्घनं च समुद्रस्य कथं नु न वृथा भवेत् कथं नु खलु वाक्यं मे शृणुयान्नोद्विजेतवा इति सञ्चिन्त्य हनुमान् चकार मतिमान् मतिं राममक्लिष्टकर्माणं स्वबन्धुमनुकीर्तयन् नैनामुद्वेजयिष्यामि तद्बन्धुगतमानसम् इक्ष्वाकूणां वरिष्ठस्य रामस्य विदितात्मनः शुभानि धर्मयुक्तानि वचनानि समर्पयन् श्रावयिष्यामि सर्वाणि मधुरां प्रब्रुवन् गिरं श्रद्धास्यति यथा हीयं सदा सर्वं समाददे इति स बहुविधं महानुभावो जगति पतेः प्रमदामवेक्षमाणः मधुरमविदथं जगादवाक्यं द्रुमविटपान्तरमास्थितो हनुमान् इति श्रीमद् रामायणे सुन्दरकाण्डे 30 सर्गः।